आज हम लोग यत् शब्द के पुल्लिंग का रूप पढ़ेंगे, वाचन करेंगे। आप लोग बोलिए यह, यो, ये, यम, यो, यान, येन, याभ्याम, यह, यस्मै, याभ्याम, येभ्यः, यस्मात्, याभ्याम, येभ्यः, यस्य, ययोः, येषां, यस्मिन्, ययोः, येषु, यः, यो, ये, यम, यो, यान, येन, याभ्याम, यह, यस्मै, याभ्याम, येभ्यः, यस्मात्, याभ्याम, येभ्यः, यस्य, ययोः, येषां, यस्मिन्, ययोः, येषु, यः, यो, ये, यम, यो, यान, येन, याभ्याम, यह, यस्मै, याभ्याम, येभ्यः, यस्मात्, याभ्याम, येभ्यः, यस्य, ययोः, येषां, यस्मिन्, ययोः, येषु, यः, यो, ये, यम, यो, यान, येन, याभ्याम, यह, यस्मै, याभ्याम, येभ्यः, यस्मात्, याभ्याम, येभ्यः, यस्य, ययोः, येषां, यस्मिन्, ययोः, येषु, यः, यो, ये, यम, यो, यान, येन, याभ्याम, यह, यस्मै, याभ्याम, येभ्यः, यस्य, ययोः, येषां, यस्मिन्, ययोः, येषु,